श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। वैयाकरणभूषणसारः सुबर्थनिर्णयः। सप्तम्याः अर्थः। सप्तम्याः अपि आश्रयः अर्थः। कारिका प्रथमकारिका कथं कृता इत्युक्ते आश्रयोऽवधिरुद्देश्यः इति। आश्रयः अवधिः उद्देश्यः सम्बन्धः शक्तिरेव वा यथा यथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः इति। सुप्रत्ययानां केषांचित् सुप्रत्ययानाम् आश्रयः अर्थः, केषांचित् अवधिरर्थः, केषांचित् उद्देश्यः अर्थः, केषांचित् सम्बन्धः अर्थः इत्येवं चत्वारः अर्थाः उक्ताः शक्तिरेव वा इति। ते च अर्थाः क्रमशः निरूप्यन्ते। प्रथमं द्वितीया तृतीया सप्तमीनाम् आश्रयः अर्थः, पंचम्याः अवधिः अर्थः, चतुर्थ्याः उद्देश्यः अर्थः, तदनन्तरं सम्बन्धः इत्युक्तं षष्ठ्याः सम्बन्धः अर्थः तदुक्तम्। इदानीं द्वितीयायाः आश्रयः अर्थः इति निरूपितं, तृतीयायाः अपि आश्रयः अर्थः इति निरूपितम्। इदानीं सप्तम्याः आश्रयः अर्थः इति निरूपणीयं। सप्तम्याः अपि आश्रयः अर्थः किं प्रमाणं? सप्तम्यधिकरणे च इति। अधिकरणे सप्तमी षट्सप्तत्यधिकशततमं पुटं 176 पक्का नंबर, पेज नंबर 176। सप्तम्यधिकरणे च इति। अधिकरणे सप्तमी। सप्तमी कस्मिन् अर्थे विहिता इत्युक्ते अधिकरणार्थे। तच्च अधिकरणम्। अधिकरणं नाम किम् इत्युक्ते आधारोऽधिकरणम् इति सूत्रात् आधारः अर्थः। सप्तमी इत्युक्ते शब्दः किञ्चित् पाठितम् इति चिन्तये किल भवतु। सप्तमी इति प्रत्ययः, शब्दः, वाचकः, तस्य अर्थः कः इत्युक्ते अधिकरणम् अर्थः। किं नाम अधिकरणम् इत्युक्ते आधारः अधिकरणम्, आधारोऽधिकरणं। तत्त्वं च आश्रयत्वम्। आधारत्वं नाम किम् इत्युक्ते आश्रयत्वम्। आश्रयत्वम्, आश्रयः, आश्रयः, आधारः, अधिकरणम् इति सर्वं तुल्यम्। आश्रयः, आधारः, अधिकरणम् इति सर्वं तुल्यम्। आश्रयत्वं नाम आधारत्वम्, अधिकरणत्वम्, अधिकरणता इति वदामः किल, इति एतत् सर्वं तुल्यं। तत्त्वं च आश्रयत्वं। तत्र आश्रयांशः शक्यः, तत्त्वम् अवच्छेदकम् इति कश्चन पक्षः। तत्र शब्दस्य कुत्र शक्तिः? आश्रये शक्तिः उत आश्रयत्वे शक्तिः? शब्दस्य आधारे शक्तिः अथवा आधारत्वे शक्तिः? शब्दस्य अधिकरणे शक्तिः उत अधिकरणतायां शक्तिः? अर्थात् तत्र व्यक्तिपक्षः जातिपक्षः इति पक्षद्वयं। व्यक्तिपक्षः इति पक्षे यदि व्यक्तिपक्षः तर्हि शब्दस्य व्यक्तिरेव अर्थः इति तन्मतं। जातिपक्षे शब्दस्य जातिरेव अर्थः। उभयविधव्यवहारोऽपि लोके अस्ति। एकं स्वीकुर्मः। इदानीं घटमानय इत्यादौ घटशब्दस्य घटव्यक्तौ शक्तिः, न तु घटत्वजातौ शक्तिः। न ब्राह्मणं हन्याति इत्यादौ ब्राह्मणशब्दस्य ब्राह्मणत्वजातौ शक्तिः, न तु ब्राह्मणव्यक्तौ शक्तिः। अत एव जातिपरतया निर्देशः इति वयं वदामः। उभयत्र न ब्राह्मणं हन्यात्, तथा न। उभयत्र कुत्रापि विद्यते वा? एकब्राह्मणस्य अन्नं करोमि इति
उभयत्र इति कश्चन पक्षः विद्यते शब्दस्य उभयत्र शक्तिः द्वौ एकं द्विकं त्रिकं चाथ चतुष्कं पञ्चकं तथा नामार्थ इति सर्वेऽपि पक्षाः शास्त्रे व्यवस्थिताः इति काचन कारिका भूषणसारस्था तत्र द्विकम् इत्यत्र शब्दस्य उभयत्र शक्तिः इति प्रतिपादितं विद्यते परन्तु ब्राह्मणं हन्यात् इत्यत्र शब्दस्य जातौ शक्तिः इत्येव परन्तु जातिः तावत् हननयोग्या नास्ति इति कारणात् तादृशब्राह्मणत्वावच्छिन्नाः सर्वाः व्यक्तयः गृह्यन्ते यतः न ब्राह्मणं हन्यात् इत्यत्र यदि उभयत्र शक्तिः स्वीक्रियते तर्हि कीदृशक्लेशः भवेत् इत्युक्ते ब्राह्मणत्वजात्यवच्छिन्ना एका एव व्यक्तिः हननयोग्या न इति स्यात् तर्हि ब्राह्मणत्वावच्छिन्न इतरव्यक्तीनां हननयोग्यता स्यात् अतः एकभिन्नव्यक्तीनां तावत् हननत्वप्रसक्तिः हननयोग्यत्वप्रसक्तिः अतः अस्माभिः जातौ शक्तिः इति अङ्गीक्रियते परन्तु जातिः न हन्तुं शक्या इति कारणात् जातिः एका एव जातिः एका इत्यभिप्रेत्य एव ब्राह्मणम् इति एकवचनं प्रयोगः तावता शब्दस्य व्यापारः परिसमाप्तः साधुः अस्ति तदनन्तरम् अर्थविषयकचर्चा ब्राह्मणत्वजातिः हननयोग्या नास्ति सर्वथा हननयोग्या या नास्ति सा तावत् न हन्तव्या इति कथनम् अनुचितं न ब्राह्मणं हन्यात् एवं च अवच्छिन्नानां सर्वासामपि व्यक्तीनां ग्रहणार्थम् इति तथा एव तत्र यतः अहं पृच्छामि कुत्रापि तत्र उभयपरतया स्वयं पृच्छ्यते वा इदानीम् अवगतं किल न कुत्रापि अस्ति वा इति मम जिज्ञासार्थम् अहं पृच्छामि कुत्रापि दृष्टं वा एवम् इति इदानीं तत्र आश्रयांशः शक्यः तत्त्वम् अवच्छेदकम् अवगतं वा इदानीं सप्तम्याः कुत्र शक्तिः इत्युक्ते आश्रये शक्तिः आश्रयत्वं कथम् अस्ति इत्युक्ते अवच्छेदकमस्ति तावदेव घटमानय इत्यत्र घट प्रातिपदिकस्य कम्बुग्रीवादिमत्पदार्थे शक्तिः घटत्वं तावत् तादृशपदार्थस्य अवच्छेदकं विद्यते तावदेव इन्विटेशन् तावत् पत्युः कृते एव दीयते परन्तु तेन सम्बद्धा अस्ति पत्नी तावदेव तद्वत् तत्र आश्रयांशः शक्यः तत्त्वम् आश्रयत्वं तावत् तत्र अवच्छेदकम् आश्रयत्वमात्रेण कर्तृ इति स्यात् किल कर्मकर्तृकरणानाम् आधारसंज्ञा स्यादेव यदि ताभिः अस्याः न बाधः स्यात् आश्रयत्वमात्रेण कर्मकर्तृकरणानाम् आधारसंज्ञा स्यात् इदानीं सप्तम्याः आश्रयः अर्थः इत्युक्ते कर्म अस्ति कर्ता अस्ति करणमस्ति इदानीं वयं किं पठामः सप्तम्याः कः अर्थः इति पठामः सप्तम्याः आश्रयः अर्थः इत्युक्तम् आश्रयत्वं तत्र अवच्छेदकं विद्यते तावत्पर्यन्तम् एकः विषयः प्रतिपादितः तदनन्तरं चर्चा विद्यते यदि आश्रयः अर्थः अथवा आश्रयत्वावच्छिन्न आश्रयः सप्तम्याः वाच्यः इति यदि स्वीक्रियते तर्हि कर्तृपदार्थः अपि आश्रयरूपः एव व्यापाराश्रयः अस्ति इदानीम् आश्रयः एव सप्तम्याः अर्थः इत्युक्तं भवता कस्य आश्रयः इति न प्रतिपादनं कृतम् एवं च सप्तम्याः आश्रयः अर्थः इत्युक्ते कर्ता अपि व्यापारस्य आश्रयः विद्यते कर्म अपि फलस्य आश्रयः विद्यते करणमपि तथा व्यापारस्य आश्रयः विद्यते इति कारणात् तेषामपि सप्तमी वाच्यत्वं स्यात् अथवा कदाचित् कर्तुः अपि अधिकरणसंज्ञा स्यात् कथं
किं नाम अधिकरणम् आधारोऽधिकरणम् इति सूत्रम् आधारः नाम कः आश्रयः इति त्वया एव इदानीम् उक्तं तर्हि यः कोऽपि आधारः यः कोऽपि आश्रयः आधारः इति कारणात् सः अधिकरणसंज्ञः स्यात् व्यापाराश्रयः आधारः अधिकरणं तर्हि अधिकरणसंज्ञा स्यात् कर्तुः वस्तुतः व्यापाराश्रयस्य कर्तृसंज्ञा एव अस्माकम् इष्टा परन्तु इदानीं तस्यापि अधिकरणसंज्ञा स्यात् फलाश्रयः अस्ति आश्रयः इति कारणात् आधारः अधिकरणसंज्ञा स्यात् तर्हि तत्र सप्तमी स्यात् संज्ञा अस्तु नाम तत्र मम को वा दोषः सर्वोऽपि लोकः तादृशसंज्ञया यदि युज्यते तर्हि मम क्लेशः नास्ति इति नैव वक्तुं शक्नुमः तां संज्ञामाश्रित्य विभक्तिप्रत्ययः स्यात् विभक्तिप्रत्ययः स्यात् इत्युक्ते अनिष्टप्रयोगः स्यात् अनिष्टप्रयोगः स्यान्नाम इत्युक्ते अनिष्टनिवृत्त्यर्थमेव किल शास्त्रम् இல்லையா ஆனால் அங்கே போய் முடிச்சிடணும் நாம் கடைசியில் ஏன் அனிஷ்டம் வந்தால் என்னென்னா அதுக்காக தான் சாஸ்திரம் ஆரம்பிச்சிதுன்னு சொல்லணும் இதானீம் ஏவம் பிருச்சதி கர்ம கர்த்திரு கரணானாம் ஆதாரசம்ஞா ஸ்யாத் இதி आश्रयत्वमात्रेण कर्मकर्तृकरणानाम् आधारसंज्ञा स्यात् इति चेत् न च स्यात् एवं चिन्ता मास्तु नैव स्यात् स्यादेव यदि ताभिः अस्याः न बाधः कदा स्यात् यदा ताभिः अस्याः बाधः न स्यात् ताभिः संज्ञाभिः अधिकरणसंज्ञायाः यदि बाधः न स्यात् तदानीम् अधिकरणसंज्ञा एव अवशिष्टा स्यात् कर्तृसंज्ञा नैव भवेत् कर्मसंज्ञा नैव भवेत् करणसंज्ञा नैव भवेत् अवगतं वा कः अभिप्रायः इत्युक्ते सर्वे अपि आश्रयाः एव कः सप्तम्यर्थः वा भवतु सप्तम्यर्थः इदानीं यः पदार्थः अस्माकम् उद्देश्यभूतः सः वा अस्तु व्यापाराश्रयः वा अस्तु फलाश्रयः वा अस्तु अथवा करणम् इति साधकतमम् इति यद् उच्यते साधकतमपदार्थः वा अस्तु सर्वोऽपि आश्रयः इति कारणात् उत्सर्गतः सर्वेषां कृते आधारत्वात् अधिकरणसंज्ञा प्राप्ता तदनन्तरं यद्यपि अयम् आधारः तथापि स्वतन्त्रः अस्ति इति कारणात् कर्तृसंज्ञा यद्यप्ययम् आधारः तथापि ईप्सिततमम् अर्थात् फलाश्रयः अस्ति इति कारणात् कर्मसंज्ञा यद्यपि अयम् आश्रयः तथापि साधकतमो विद्यते इति कारणात् करणसंज्ञा एवञ्च ताभिः संज्ञाभिः अस्याः संज्ञायाः बाधः भवति यदि ताभिः संज्ञाभिः अस्याः संज्ञायाः बाधः न भवेत् तदानीं सर्वेषामपि अधिकरणं स्यात् अत्तैके कृत्वा चिन्ता அத்தைக்கு மீசை முளைச்சா வேணா சித்தப்பான்னு கூப்பிட்டுக்கலாம்டா மீசை தான் முளைக்கிறது இல்லையே அப்படின்னு சொல்கிறான் மாதிரி சியாதேவ ஆகும் எப்போ ஆகும் यदि ताभिरस्याः बाधः न स्यात् कारके इत्यधिकृत्य विहित सप्तम्याः क्रियाश्रयः इत्येव यद्यपि तात्पर्यं तथाप्यत्र कर्तृकर्मद्वारा तदाश्रयत्वम् अस्त्येव तदनन्तरम् इदानीं आधारोऽधिकरणम् इति सूत्रम् उद्देश्यः आधारः विधेयं तावत् अधिकरणसंज्ञा विधेया विद्यते आश्रयः इति सामान्यपदम् आश्रयः इत्युक्ते जिज्ञासा भवेत् कस्य आश्रयः यतः बहवः पदार्थाः सन्ति बहूनां पदार्थानां बहवः आश्रयाः सन्ति एवञ्च कस्य आश्रयः इदानीम् अभिप्रेतः आधारशब्देन कस्य आश्रयः इदानीम् उद्दिष्टः इति प्रश्नः तदानीं वदति वस्तुतः किं वक्तव्यं कारके इति अधिकारः विद्यते कारके इत्यधिकृत्य आधारः अधिकरणम् इति उक्तम् एवञ्च कारकशब्दस्य क्रियार्थः तादृश अधिकारे अयम् आधारशब्दः प्रयुक्तः इति कारणात् क्रियायाः यः आश्रयः क्रियायाः यः आधारः स एव अधिकरणं स्यात् किल
स एव अधिकरणं स्यात् किल। तर्हि क्रियायाः आश्रयः कः? कर्ता एव। कर्तुः का संज्ञा स्यात्? अधिकरणसंज्ञा स्यात् किल इति प्रश्नः। वदति कारके कारके इत्यधिकृत्य विहितसप्तम्याः कारके इत्यधिकृत्य विहितसप्तम्याः क्रियाश्रयः कारके इत्यधिकृत्य विहितसप्तम्याः एवमस्ति वा? सप्तमी केन सूत्रेण विधीयते? सप्तमी केन? सप्तम्यधिकरणे च इति सूत्रेण। कारके इति तावत् संज्ञाप्रकरणम्। अतः अन्यस्मिन् प्रकरणे तत् सूत्रमस्ति, अन्यस्मिन् प्रकरणे एतत् सूत्रमस्ति, अर्थात् सूत्रद्वयम्। आधारोऽधिकरणम् इति एकं सूत्रं, तत् संज्ञासूत्रं। सप्तम्यधिकरणे च इति तावत् सप्तमी विभक्तिप्रत्ययविधायकसूत्रं, विधिसूत्रं तत्। आधारोऽधिकरणम् इति सूत्रे एव कारके इति अस्ति। सप्तम्यधिकरणे च इति सूत्रे तावत् अभिहिते इत्येव सूत्रमस्ति। एवञ्च सप्तमी विधानकाले यस्मिन् प्रकरणे सप्तमी विधीयते तस्मिन् प्रकरणे कारके इति सूत्रं नास्ति, तस्मिन् प्रकरणे अभिहिते इत्येव सूत्रम्। अनन्तरं पश्यतु एकवारम्, एवमेव अस्ति वा इति पश्यतु। इदानीं वदामि, मां पश्यतु। अतः सप्तमी विधानकाले तावत् अनभिहिते अधिकरणे सप्तमी इत्येव अन्वयः। कारके इति पदस्य अत्र अन्वयप्रसक्तिरेव नास्ति, तथापि ग्रन्थस्य अयमाशः कल्पनीयः अस्माभिः। कथम् इत्युक्ते कारके इत्यधिकारे आधारोऽधिकरणम् इति विहितत्वात् सप्तम्यधिकरणे च इति सूत्रे अधिकरणं नाम आश्रयरूपपदार्थः गृह्यते किल, स च आश्रयः क्रियायाः आश्रयः ग्राह्यः। एवञ्च क्रियायाः यः आश्रयः स एव अधिकरणं, तादृश अधिकरणे एव सप्तमी भवति इति किल अर्थः वर्णनीयः इति सः पृच्छति। पुनः पठामि, पश्यतु। कारके इत्यधिकृत्य विहितसप्तम्याः क्रियाश्रयः इत्येव यद्यपि तात्पर्यं, तदेव तात्पर्यं, तथापि अत्र कर्तृकर्मद्वारा तदाश्रयत्वम् अस्त्येव। तथापि अत्र कर्तृकर्मद्वारा तदाश्रयत्वं, साक्षात् क्रियायाः यः आश्रयः सः तावत् कर्ता एव, साक्षात् क्रियाजन्यफलस्य यः आश्रयः सः कर्म एव। परन्तु कर्तृद्वारा अथवा कर्मद्वारा क्रियायाः, धात्वर्थक्रियायाः, प्रयुक्तधात्वर्थक्रियायाः यः आश्रयः स एव आधारः, स एव अधिकरणसंज्ञकः, तस्मिन्नेव सप्तमी भवति इति अस्माभिः ग्राह्यं। स्वयं वदति कारके इत्यधिकृत्य विहितसप्तम्याः क्रियाश्रयः इत्येव यद्यपि तात्पर्यं, तथाप्यत्र कर्तृकर्मद्वारा तदाश्रयत्वमस्त्येव। कर्तृकर्मद्वारा सर्वथा आधारपदार्थः क्रियाश्रयः नास्ति इति न, साक्षात् क्रियाश्रयः नास्ति, अपि तु कर्तृद्वारा कर्मद्वारा क्रियाश्रयः अस्त्येव। एवञ्च अयमपि क्रियाश्रयः एव। एवञ्च साक्षात् क्रियाश्रयः कर्ता, साक्षात् फलाश्रयः कर्म, कर्तृद्वारा अथवा कर्मद्वारा क्रियाश्रयः आधारः इति विवेकः। न च एवमपि साङ्कर्यमेव स्यादिति वाच्यं निरूपकभेदेन भेदात्। फलनिरूपिताधारः द्वितीयार्थः, व्यापारनिरूपितस्तु तृतीयार्थः, कर्तृकर्मव्यापारफलनिरूपितः सप्तम्यर्थः। इदानीं साङ्कर्यं भवति। साङ्कर्यम् इत्युक्ते क्रियाश्रयत्वं त्रिष्वपि अस्ति। कर्तृपदार्थोपि क्रियाश्रयः, कर्मपदार्थोपि क्रियाश्रयः। कर्म तावत् फलद्वारा क्रियायाः आश्रयः भवति। कर्मणि यत् फलं विद्यते तादृशफलजनकव्यापारः। एवञ्च स्वनिष्ठफलजनकत्वसम्बन्धः विद्यते। स्वम् इति किं गृह्यते? कर्मकारकं गृह्यते। तन्निष्ठं फलं, तादृशफलस्य जनकः कश्चन व्यापारः। एवञ्च व्यापारः नाम क्रिया। एवञ्च क्रियया सह एतादृशसम्बन्धः अस्ति कर्मणः। एवञ्च क्रियया सह कर्तुः अपि सम्बन्धः विद्यते, फलस्यापि सम्बन्धः विद्यते, तदनन्तरम् अस्य अधिकरणस्यापि सम्बन्धः इति कारणात् साङ्कर्यमेव किल। क्रियाश्रयत्वं त्रिष्वपि अस्ति इति साङ्कर्यम्। एक एव धर्मः भिन्नभिन्न
भिन्नभिन्नेषु अस्ति इति चेत् साङ्कर्यमेव किल। तर्हि भिन्नभिन्नपदार्थत्वेन गणनं न स्यात्, सर्वेषामपि एकपदार्थत्वेन कर्तृत्वेन कर्मत्वेन अथवा अधिकरणत्वेन एव गणनं स्यात् इति तस्य तात्पर्यं। न च एवमपि साङ्कर्यं स्यात् इति वाच्यं निरूपकभेदेन भेदात्। यद्यपि क्रियाश्रयत्वम् अस्ति तथापि निरूपकः त्रिष्वपि भिद्यते। कर्तृविषये निरूपकः अन्यः, कर्मविषये निरूपकः अन्यः, अधिकरणविषये निरूपकः अन्यः। कथं? फलनिरूपिताधारः द्वितीयार्थः। इदानीं द्वितीयायाः कः अर्थः? आश्रयः अर्थः। आश्रयः नाम आधारः। कीदृश आश्रयः? फलनिरूपिता आश्रयः। इदानीं किं तण्डुलं पचति इत्यत्र द्वितीया विभक्तिः प्रयुज्यते। इदानीं द्वितीयायाः कः अर्थः? आश्रयः अर्थः। तर्हि आश्रयः कः? तण्डुलः एव। तण्डुलः एव आश्रयः। तण्डुलः आश्रयः इत्यत्र निरूपकः कः? फलमेव। यावत्पर्यन्तं विक्लितिः इति कश्चन पदार्थः नास्ति तावत्पर्यन्तं तण्डुलः आश्रयः न भवति। यावत्पर्यन्तं कश्चन पुत्रः नोदेति तावत्पर्यन्तं काचन स्त्री माता न भवति किल। अतः स्त्रीनिष्ठमातृत्वनिरूपकः भवति सः सुतः। तद्वत् तण्डुलनिष्ठ आश्रयत्वनिरूपकः भवति फलं, निरूपकं भवति फलम्। एवञ्च निरूपकः तत्र फलं। यदि कस्मिंश्चित् पदार्थे आश्रयत्वनिरूपकः फलम् अस्ति, आश्रयत्वनिरूपकं फलम् अस्ति, तर्हि सः आधारः द्वितीयावाच्यः एव भवितुमर्हति। यदि कश्चन पदार्थः आश्रयीभूतः कश्चन पदार्थः कर्तृद्वारा कर्मद्वारा वा कर्तृकर्मव्यापारफलनिरूपितः आश्रयः। यदि कस्मिंश्चित् पदार्थे आश्रयत्वं कर्तृकर्मव्यापारफलनिरूपितं स्यात् तर्हि सः आधारः किं भवति? सप्तम्यर्थः भवति। तदेव अधिकरणं। कर्तृकर्मव्यापारफलनिरूपकः, कर्तृव्यापारनिरूपकः, कर्तृव्यापारनिरूपितः आश्रयः, निरूपितम् आश्रयत्वं. इङ्गेंद अङ्ग वर्तते, इङ्गेंद अङ्ग पोर्दनो ओन्लि यदि कस्मिंश्चित् यदि कश्चन आश्रयः, यदि कस्मिंश्चित् पदार्थे विद्यमानम् आश्रयत्वं, विद्यमानस्य आश्रयत्वस्य निरूपकं भवति फलं, साक्षात् न कर्मद्वारा निरूपकं भवति। कर्मद्वारा तत्र फलाश्रित कर्मद्वारा व्यापारः, व्यापारस्य आश्रयः, परन्तु कर्मद्वारा एव तादृश आश्रयत्वं सम्भवति। कुत्र? स्थाल्यां पचति इति वदामः। देवदत्तः महानसे स्थाल्यां तण्डुलं पचति। महानसे इत्यपि सप्तमी विद्यते, स्थाल्याम् इत्यपि सप्तमी विद्यते। स्थाली अपि पाकक्रियायाः आश्रयः अस्ति। स्थाली अपि पाकक्रियायाः आश्रयः भवति महानसोऽपि। परन्तु महानसः कर्तृद्वारा इत्युक्ते देवदत्तद्वारा पाकक्रियायाः आश्रयः भवति। स्थाली तावत् कर्मद्वारा तण्डुलद्वारा पाकक्रियायाः आश्रयः भवति। तण्डुलस्य पाकक्रियायाश्च साक्षात् सम्बन्धः नास्ति। तण्डुलः तावत् विक्लित्तिरूपफलस्य आश्रयः। तादृशविक्लित्तिरूपफलस्य च जनकः अस्ति सः पाकव्यापारः। एवञ्च स्थाल्याः तण्डुलेन सह सम्बन्धः, तण्डुलस्य विक्लित्तिरूपफलेन सह सम्बन्धः, विक्लित्तिरूपफलस्य पाकव्यापारेण सह सम्बन्धः। एवं रीत्या व्यापारस्य आश्रयः अस्ति स्थाली।
देवदत्तः महानसे स्थाल्यां तण्डुलं पचति इति स्वीकुर्मः। तदेव वदति यः आश्रयः कर्तृकर्म व्यापार फलनिरूपितः अस्ति। सर्वत्र कर्मं न भवति, कर्तृव्यापारनिरूपितः अथवा कर्मफलनिरूपितः इत्येवं वक्तव्यम्। सर्वत्र निरूपितशब्दः एव अस्ति वा भवतु। एवं च यत्किञ्चिन्निष्ठ आश्रयत्वस्य निरूपकः यदि कर्तृव्यापारः भवति अथवा कर्मफलं भवति तर्हि तादृश आश्रयः किमिति उच्यते? सप्तम्यर्थः भवति। तदेव अधिकरणम्। व्यापारनिरूपितस्तु तृतीयार्थः तदुक्तं किल, मध्ये अहं त्यक्तवान्। फलनिरूपिताधारः द्वितीयार्थः, व्यापारनिरूपिताधारः तृतीयार्थः। कुत्र? कर्तरितृतीयविषये रामेण बाणेन हतो वाली। रामेण तत्र तृतीयायाः कः अर्थः? व्यापारनिरूपित आश्रयः। रामः एव आश्रयः। कस्य आश्रयः इत्युक्ते व्यापारस्य। एवञ्च रामनिष्ठ आश्रयत्वस्य निरूपकः भवति व्यापारः। व्यापारनिरूपितः अस्ति रामनिष्ठ निरूपितम् अस्ति रामनिष्ठम् आश्रयत्वं। तादृश आश्रयत्वस्य वाचकः भवति कः इत्युक्ते तृतीया विभक्तिप्रत्ययः। एवञ्च द्वितीयायाः अपि आश्रयः अस्ति, आश्रयः अर्थः। तृतीयायाः अपि आश्रयः अर्थः। तद्वत् सप्तम्याः अपि आश्रयः अर्थः। परन्तु निरूपकः यदि भिद्यते साङ्कर्यं भवति किल इति चेत् न, यदि निरूपकः भिद्येत तदानीं विभक्तिप्रत्ययोऽपि भिद्यते। आश्रयत्वेन सह न गृह्यते। प्रथमार्थ रामः वालिनं हन्ति हतवान् इत्यत्र तावत् रामः व्यापाराश्रयत्वेन न गृह्यते। व्यापाराश्रयत्वेन रामः न गृह्यते। विभक्तिप्रत्ययस्य तथा अर्थः नास्ति। यद्यपि सः व्यापाराश्रयः एव, सः व्यापाराश्रयः इत्यत्र नास्ति संशयः, तथापि विभक्तिप्रत्ययस्य तथा न अर्थः। विभक्तिप्रत्ययः तावत् केवलं प्रातिपदिकार्थे एव भवति। प्रथम तदनन्तरमेव तस्य कर्तृविशेषत्वेन सामान्यकर्त्रा सह अभेदेन अन्वयः। राम अभिन्न आश्रय इति तत्र आख्यातस्य एव आश्रयः, तस्य एव आश्रयः अर्थः। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः। अतः व्यापाराश्रयः इति केन प्रतिपाद्यते इत्युक्ते आख्यातप्रत्ययेन प्रतिपाद्यते। तदनन्तरम् अनयोः उभयोः अपि अभेदेन अन्वयः तावदेव अनेन क्रियते। तत्र वक्ष्यमाणः विषयः अस्ति, अनन्तरं वदामि। स्थाल्यादेः समाप्तं वा? स्थाल्यादेः भूतलकटादेश्चेति स्थाल्यां पचति भूतले वसति कटे शेते इत्याद्युपपद्यते। सर्वं स्थाल्यादेः भूतलकटादेश्च इति अवगतं किल? स्थाल्यां पचति इति, भूतले वसति, कटे शेते इत्याद्युपपद्यते। किमर्थम् एतत्
स्थाल्यादेः भूतलकटादेश्च कटादेश्च किं सिद्ध्यति आश्रयत्वम् अस्ति एव तत्र अन्वयः इतः पूर्वं तथाप्यत्र कर्तृकर्मद्वारा तदाश्रयत्वं कस्य अस्ति कर्तृकर्मद्वारा तदाश्रयत्वं तत्र स्थाल्याः कर्मद्वारा क्रियाश्रयत्वम् अस्ति भूतले वसति इत्यत्र तावत् भूतलस्य कर्तृद्वारा कटे शेते इत्यत्रापि कर्तृद्वारा इत्यादि उपपद्यते तत्र अन्वयः मध्ये ब्राकेट् तन्मध्ये कानिचन वाक्यानि सन्ति तानि वाक्यानि त्यक्त्वा इति पश्यामः तदानीम् उपरि विद्यमानवाक्येन सह अस्य सम्बन्धः अस्ति उपरि किमुक्तं कर्तृकर्मद्वारा तदाश्रयत्वम् अस्ति एव स्थाल्यादेः भूतलकटादेश्च इति हेतोः स्थाल्यां पचति भूतले वसति कटे शेते इत्यादि उपपद्यते स्थाल्यां पचति तदेव अलं भूतले वसति कटे शेते एकमेव अलं कटे शेते इति तावत् औपश्लेषिक आधारस्य उदाहरणं भूतले वसति इति तावत् तत्रापि उपश्लेषः एव यतः भूतलम् इति तावत् सम्पूर्णभूमिः गृह्यते न तु एकदेशः कटे शेते इत्यत्रापि एकदेशसम्बन्धः एव विशेषः नास्ति इत्येव चिन्तये यदि अस्ति तदानीम् अनन्तरं वदामि कर्तृकर्मव्यवहितां तदेव किल कर्तृकर्मव्यवहिताम् असाक्षाद्धारयत्क्रियाम् उपकुर्वत्क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतं शास्त्रे अधिकरणं स्मृतं किं क्रियासिद्धौ उपकुर्वत् क्रियासिद्धिं प्रति क्रियासिद्ध्यर्थं यत् उपकुरुते यत् कारकम् उपकुरुते तत्कारकम् अधिकरणं क्रियासिद्धौ उपकुर्वत् अधिकरणं यत् उपकुर्वदस्ति तत् अधिकरणं स्मृतं क्रियाम् उपकुर्वत् क्रियासिद्धौ क्रियाम् उपकुर्वत् अथवा क्रियाम् असाक्षात् धारयत् तदेव किल कर्तृकर्मव्यवहिताम् असाक्षात् धारयत् क्रियां धारयति इत्युक्ते क्रियायाः आश्रयः अस्ति साक्षादाश्रयः न अपि तु कर्तृकर्मव्यवहितां क्रियां कर्तृद्वारा कर्मद्वारा क्रियां धारयति एवं यदस्ति एवं क्रियासिद्धौ यत् उपकुर्वदस्ति तत्कारकम् अधिकरणं कर्मकर्तृव्यवहिताम् असाक्षात् धारयत् क्रियाम् उपकुर्वत् क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतम् एतच्च त्रिविधम् औपश्लेषिकम् एतच्च इति किम् एतच्च अधिकरणम् औपश्लेषिकम् अधिकरणं वैषयिकम् अधिकरणम् अभिव्यापकम् अधिकरणं कटे शेते गुरौ वसति मोक्षे इच्छा अस्ति तिलेषु तैलम् इति अत्रापि चत्वारि उदाहरणानि दत्तानि अस्माभिरेव ग्राह्यानि कटे शेते उपश्लेषः नाम सम्बन्धः इत्युक्ते एकदेशसम्बन्धः स्वीक्रियते कटे शेते इत्युक्ते कटस्य एकदेशे एव बालः शेते एवञ्च कटशब्दः तावत् सः महान् अस्ति प्रायः तत्र षड्करपरिमितविस्तारयुक्तः तद्वत् त्रिहस्त अथवा द्विहस्त आयामविशिष्टः विद्यते सः कटः परन्तु तस्मिन् कटे एकस्मिन् एव कोणे बालः शेते कटः इत्युक्ते सम्पूर्णकटः ग्राह्यः आयाम विस्तारयुक्तः कटः ग्राह्यः परन्तु सम्पूर्णः कटः बालद्वारा शयनस्य आधारः न भवति कटस्य एकदेशः एवञ्च यदि
घटस्य एकदेशः एव वस्तुतः आश्रयः शयनाश्रयः कर्तृभूतबालद्वारा तन्निष्ठशयनक्रियायाः कः आश्रयः इत्युक्ते एकदेशघटः एव घटस्य एकदेशः एव तथापि यद्यपि एकदेशे विद्यमानम् आश्रयत्वं सर्वस्मिन्नपि घटे आरोप्य सम्पूर्णघटः इत्युक्ते सम्पूर्णः एव घटः इति सम्पूर्णः घटः आश्रयः अथवा अधिकरणमस्ति इति व्यवहारः एतादृशव्यवहारः यत्र अस्ति तत्र तत् अधिकरणम् औपश्लेषिकम् अधिकरणम् गुरौ वसति इत्यत्रापि गुरुसमीपे वसति गुरुणा सह तस्य सम्बन्धः उपश्लेषः घटे यथा वा सम्बन्धः तादृशसम्बन्धोऽपि अत्र नास्ति वास्तविकं सङ्घर्षरूपः सम्बन्धः तत्र अस्ति गुरौ वसति इत्युक्ते गुरुसमीपे वसति गुरुणा सह सम्बन्धः तावदेव गुरुशिष्यभावः अध्यापनरूपसम्बन्धः अस्ति तावदेव गुरौ वसति मोक्षे इच्छा अस्ति इत्यत्र तावत् कीदृश वैषयिकम् अधिकरणं मोक्षः वैषयिकम् अधिकरणम् अस्ति इच्छायाः इच्छा अस्ति इति इच्छा एव तत्र कर्त्री विद्यते अस्ति इति सत्ता क्रिया एवञ्च मोक्षः इच्छाद्वारा सत्तारूपक्रियायाः आश्रयः अस्ति अवगतं वा किञ्च मोक्षस्य इच्छायाश्च सम्बन्धः कीदृशः यथा वा घटस्य बालस्य च सम्बन्धः एकदेशे सम्बन्धः तद्वत् मोक्षस्य इच्छायाश्च किम् एकदेशे सम्बन्धः अथवा सम्पूर्णसम्बन्धः इत्युक्ते सम्बन्धः एव नास्ति केवलं मोक्षः विषयः अस्ति इच्छा तावत् सविषया अतः इच्छायां कश्चन विषयः स्यात् इदानीं मोक्षः विषयः अस्ति तावदेव एवञ्च विषयत्वसम्बन्धः कः विषयः अस्ति मोक्षः विषयः अस्ति इच्छायां मोक्षः विषयः अस्ति अतः इदम् अधिकरणं मोक्षः अधिकरणं भवति वैषयिकं विषयस्सन् अधिकरणं भवति इत्यर्थः इच्छायां विषयस्सन् इच्छाद्वारा सत्तायाः अधिकरणम् अस्ति न तु इच्छायाः सत्तायाः अधिकरणम् एतादृशम् अधिकरणं वैषयिकं तिलेषु तैलम् इति वदामः तिलाः इति स्वीकुर्मः तिलाः इत्युक्ते बहवः तिलाः अस्ति तिलेषु तैलमस्ति तैलं कुत्र अस्ति तत्र बहूनां तिलानां मध्ये किं केषुचित् तिलेषु एव तैलम् अस्ति इति स्वीकर्तव्यम् अथवा एकः तिलः स्वीक्रियते तस्मिन् तिले एकस्मिन् कोणे एव तैलमस्ति वा सम्पूर्ण अवयवे तैलमस्ति वा सत्यम् अतः सर्वमपि तिलम् अभिव्याप्य सम्पूर्णतया अभिव्याप्य तैलम् अस्ति इदानीं वदामि तिलेषु तैलम् अस्ति इत्यत्र तैलम् अस्ति इति क्रियायां सत्तारूपक्रियायां तैलमेव कर्तृ अस्ति एवञ्च तिलाः कर्तृभूततैलद्वारा सत्तां प्रति आश्रयाः सन्ति तदनन्तरं तिलानां तैलस्य च सम्बन्धः कीदृशः किम् एकदेशसम्बन्धः अथवा तैलं प्रति तिलाः विषयाः सन्ति न विषयाः न भवितुमर्हति अथवा सम्पूर्णसम्बन्धः इत्युक्ते सम्पूर्णसम्बन्धः विद्यते अतः अभिव्यापकः अस्ति अभिव्याप्य तिष्ठति तैलान् अभिव्याप्य तिष्ठति तिलान् अभिव्याप्य तिष्ठति तैलं तिलान् अभिव्याप्य तिष्ठति तैलम् एवञ्च अभिव्यापकरूपम् अधिकरणं विद्यते किम् अधिकरणानि सन्ति तिलाः तिलेषु तैलमिति एतच्च संहितायामिति सूत्रे भाष्ये स्पष्टम् इति समाप्तम्।
अवधिः पञ्चम्यर्थः पाठितं किल। इदानीं वदतु कः संशयः। मोक्षे इच्छा अस्ति कर्तृकर्मद्वारा इत्युक्ते मुमुक्षुः द्वारा तथा न इदानीं किं वाक्यं प्रयुक्तं मोक्षे इच्छा अस्ति कस्य मुमुक्षोः इति स्वीक्रियतां मुमुक्षोः मोक्षे इच्छा अस्ति तावदेव इच्छायाः केन सह सम्बन्धः इति तु मुमुक्षुणा सह सम्बन्धः मुमुक्षुः इति कश्चन तस्य इच्छा इति कश्चन गुणः अस्ति एवञ्च मुमुक्षुनिष्ठा या इच्छा सा अस्ति इच्छा अस्ति मुमुक्षोः वार्ता एव अत्र नास्ति भवता पृष्टमिति अहं वदामि इच्छा एव कर्त्री विद्यते इच्छा अस्ति का अस्ति इच्छा अस्ति मुमुक्षुः अस्ति वा न वा इति त्यज्यताम् அதை பற்றி நான் தப்புன்னு சொல்ல வரல அது इदानीं प्रयोगः कः इच्छा अस्ति तर्हि अस्ति इत्यत्र सत्तारूपक्रियायां कर्त्री अस्ति इच्छा एव तावदेव நான் சொல்கிறேன் धावनं चलति पाकः प्रचलति पठनं प्रचलति சொல்லக்கூடாதா पठनं चलति इति वदामि पठनम् इति व्यापारः स एव व्यापारः कर्ता भवति विवक्षा सर्वत्र भवति किल गुणः कर्ता न भवति वा भवति इच्छा अस्ति ಎಲ್ಲ ಪ್ರಯೋಗಂ தானே இதெல்லாம் என்ன एवञ्च इदानीं का इच्छा एव कर्त्री विद्यते अதான் சொன்னேன் மறந்துட்டீங்க கர்த்தான் முமுட்சுக்கெலாம் போவே வேண்டாம் இச்சாவே கர்த்தா அதான் சின்ன பசங்களுக்கு அதெல்லாம் ஒரு கஷ்டம் பசங்கள்லாம் என்ன பண்ணிருப்பாங்க கர்த்தானோன்னா அவன் தாடி மீசை வச்சுட்டு நல்லா அப்படி இவன் கர்த்தானாலே ஒரு மனுஷன்னு ஒரு மனசில் பதிஞ்சிடுது அப்படி இல்லடான்னு அவனை கொண்டு வரணும் அது கொஞ்சம் கஷ்டம்தான் அவனுக்கு அது புரியறதுக்கே ஒரு கிளாஸ் ஆகிடும் அவனுக்கு ஏன்னா ஆரம்பத்தில் கர்த்தான்னு நம்ம சொல்ல உதாரணம்லாம் வந்து அது மாதிரி சொல்லிட்டோம் கர்த்தானா ஒரு மனுஷன் மாதிரி இருக்கணும் தாடி வச்சுக்கணும் மீசை வச்சுக்கணும் அது அப்படின்னு அதெல்லாம் இல்லைடா எல்லாம் கர்த்தான்னு சொல்லணும் அது வரணும் அவகதம்பா कटेशेते इत्यपि औपश्लेषिकं कटः औपश्लेषिकम् आधारः गुरौ वसति इत्यत्रापि गुरुः औपश्लेषिकम् अधिकरणं सत्यं सोन्नन नान आमां मोक्षे इच्छा अस्ति इत्यत्र मोक्षः वैषयिक अधिकरणं तिलेषु तैलम् इत्यत्र तिलाः वैषयिकाः तिलाः अभिव्यापकानि अधिकरणानि तिलाः अभिव्यापकानि अधिकरणानि एवं समाप्तम् फले इच्छा अस्ति तत्रापि एवमेव इत्युक्ते खादनव्यापारे इच्छा द्वारा यदि यदा यदा इच्छा कर्त्री अस्ति अथवा ज्ञानं कर्तृ अस्ति तदानीं वैषयिक अधिकरणमेव सम्भवति व्याकरणे इच्छा अस्ति सामीप्यम् अधिकरणम् एकम् अधिकरणं चतुष्टयं तद् प्रकृते इदानीं गुरौ वसति इति तदनुग्रहार्थमेव भवेत् एवं गङ्गायां घोषः वा तत्र लक्षणं नास्ति वा अस्ति परन्तु तत् सामीप्याधिकरणं किमर्थं यदि सामीप्ये सप्तमी तर्हि लक्षणायाः आवश्यकता नास्ति किल सत्यं लक्षणायामपि सप्तमी विभक्तेः अर्थः कः इत्युक्ते अधिकरणमेव सत्यं तत्र अधिकरणं सम्भवति एव किल तादृश अधिकरणः सामीप्य भोः सप्तम्याः यदि सामीप्यमर्थः तर्हि लक्षणायाः आवश्यकता नास्ति किल लक्षणा नावश्यकी सप्तमी नास्ति चेत् लक्षणः न कथं वदतु प्रथमं लक्षणं स्वीकृत्य वदतु गङ्गायां दोषः इत्युक्ते गङ्गातीरे शक्तिः विद्यते गङ्गा इति प्रातिपदिकं विद्यते ङि इति प्रत्ययः विद्यते एवं किल लक्षणा कुत्र स्वीक्रियते प्रातिपदिके लक्षणा उत प्रत्यये लक्षणा प्रत्यये एव प्रातिपदिके एव लक्षणा तर्हि गङ्गा प्रातिपदिकस्य कः अर्थः
गङ्गातीरम् इत्यर्थः गङ्गाप्रातिपदिकस्य गङ्गातीरम् इत्यर्थः इदानीं सप्तमी विद्यते वा न वा सप्तम्याः कः अर्थः अधिकरणमर्थः इत्युक्ते गङ्गातीरे घोषः इति स्यात् कः क्लेशः यदा लक्षणा स्वीक्रियते तर्हि गङ्गाशब्दः एव गङ्गातीरं बोधयेत् लक्षयेत् भवतु गङ्गातीरं लक्षयति तर्हि इदानीं गङ्गातीररूपपदार्थः बुद्धौ प्राप्तः स च तीररूपपदार्थः इदानीम् अधिकरणमस्ति इति बोधनार्थं सप्तमी विषये किमपि डिस्टर्ब् न क्रियते विभक्तिप्रत्ययविषये लक्षणं नाङ्गीक्रियते नास्ति इति न उक्तं किल अस्माभिः किम् उक्तम् अस्ति भोः गङ्गायाम् इति ङी प्रत्ययः अस्ति प्रत्ययस्य किम् कः अर्थः इत्युक्ते अधिकरणमर्थः प्रकृते गङ्गाशब्दस्य गङ्गाप्रवाहः पचति इत्यत्रापि नी प्रत्ययः अस्ति गङ्गायाम् इत्यत्रापि नी प्रत्ययः अस्ति परन्तु गङ्गायाम् इत्यत्र नी प्रत्ययात् एव गङ्गापदस्य तीरम् इति अर्थः अवगम्यते खलु किं स्थाल्याम् इत्यत्र विद्यमान नी प्रत्ययेन स्थालि समीपम् इति अर्थः न बुध्यते परन्तु गङ्गायाम् इत्यत्र विद्यमान स्थालि समीपं प्रत्ययविषये चिन्ता एव मास्तु उभयत्र तत्रापि स्थाल्याम् अस्ति अत्रापि गङ्गायाम् इत्यस्ति उभयत्र प्रत्ययस्य अधिकरणमेव अर्थः प्रत्ययोत्पत्तिः शक्यार्थमादाय एव उत्पद्यते प्रत्युत्पत्तिः शक्यार्थमादाय एव भवति सप्तमी कदा भवति स्थाली शब्दस्य कः अर्थः कश्चन पदार्थविशेषः प्रत्ययार्थः तं प्रत्ययार्थमादाय एव ङी इति सप्तमी विभक्तिः भवति स्थाल्यां गङ्गायाम् इत्यत्रापि यदा सप्तमी प्रत्ययः उत्पद्यते तदानीं तीररूपपदार्थं न जानाति सः प्रत्ययः यः वैयाकरणः अस्ति सः प्रक्रियादशायां तीररूपं पदार्थं बुद्धौ कृत्वा न प्रक्रियां कुरुते गङ्गायाम् इत्यत्र गङ्गा इत्युक्ते प्रवाहः इति तावन्तमेव अर्थम् आदाय गङ्गायाम् इति परिष्कारं कुरुते तदनन्तरमेव किं भवति परिनिष्ठितस्य पदस्य पदान्तरेण सह यदा प्रयोगः तदानीं श्रोतुः अनुपपत्तिः भवति इदानीं गङ्गायां घोषः अस्ति इति प्रयुज्यते घोषस्य अधिकरणं गङ्गाप्रवाहः न भवितुमर्हति परन्तु गङ्गायां घोषः इति अयं प्रयुङ्क्ते एवञ्च श्रोता किं कुरुते गङ्गा इति प्रातिपदिकभागस्य गङ्गातीरे लक्षणा इति व्यापारद्वारा गङ्गा इति प्रातिपदिकं गङ्गातीरं बोधयति इति सः श्रोता गृह्णाति वदामि किमर्थं ङी प्रत्ययः किमर्थं ङी वा भवतु सुप् वा भवतु सर्वत्र केवलं सप्तमी विषये एव वदामि सप्तमी विषये एव लक्षणा इति न मञ्चाः क्रोशन्ति इति वदामः प्रथमा एव अस्ति तत्र काकेभ्यः दधि रक्ष्यताम् इति वदामः पञ्चमी अस्ति विभक्तिप्रत्ययविषये किमर्थं चिन्ता विभक्तिप्रत्ययः त्यज्यतां गङ्गा इति पदं लक्षणा व्यापारद्वारा गङ्गातीरं बोधयति एवञ्च अयं प्रयोक्ता विद्यते किल सः गङ्गा इति प्रातिपदिकेन प्रयुक्तेन गङ्गा इति प्रातिपदिकेन लक्षणाव्यापारद्वारा गङ्गातीरं बोधयितुम् इच्छति इति श्रोता तावत् तात्पर्यं गृह्णाति यदि तादृशतात्पर्यं न गृह्यते तर्हि प्रयोगः अनुपपन्नः स्यात् एवञ्च गङ्गातीररूपपदार्थं गृह्णाति तदनन्तरं सप्तमी अस्ति एवञ्च इदानीं सप्तमी किं कुरुते इत्युक्ते गङ्गातीरनिष्ठ अधिकरणत्वं बोधयति गङ्गानिष्ठ अधिकरणत्वं बोधयति
अथवा गङ्गातीरनिष्ठ अधिकरणत्वं बोधयति इति संशये गङ्गातीरनिष्ठमधिकरणत्वं बोधयति तावदेव। अत एव तदनन्तरं कः क्लेशः? इदानीमेव वैयाकरणैः किञ्चित् रहस्यं किञ्चित् एवं प्रतिपादितं। पश्य, प्रयोगकाले प्रयोक्त्रा गङ्गानिष्ठम् अधिकरणत्वं बोधयितुं सप्तमी प्रयुक्ता। तदनन्तरं श्रोत्रा किं कृतम्? अनुपपत्तिः, तात्पर्य अनुपपत्तिः भवति अथवा अन्वयानुपपत्तिः भवति इत्येतत् सर्वं मनसि निधाय श्रोता गङ्गातीरपदार्थे निष्ठम् अधिकरणत्वं सप्तमी बोधयति इति गृह्णाति। तर्हि कथम् एवं भेदः? श्रोतुः प्रयोक्तुः तावत् गङ्गानिष्ठ अधिकरणत्वबोधनाय सप्तमी प्रयोगः, प्रयोक्तुः इति उक्तवान् किल? श्रोता तावत् गङ्गातीरनिष्ठ अधिकरणत्वं बोधयति इयं सप्तमी इति गृह्णाति। कथं वा अयं भेदः अनुचितः किल इति चेत् तदर्थमेव लक्षणान् गङ्गा तत्र शक्यतावच्छेदकस्य आरोपः एव लक्षणा। गङ्गा इति शब्दः विद्यते, तस्य अर्थः गङ्गाप्रवाहः, शक्यः। शक्यतावच्छेदकं किम् इत्युक्ते गङ्गात्वम्। इदानीं गङ्गायां मीनाः सन्ति इत्यत्रापि गङ्गात्वावच्छिन्न गङ्गानिष्ठ अधिकरणत्व बोधकः एव भवति सप्तमी प्रत्ययः। गङ्गायां घोषः अस्ति इत्यत्रापि गङ्गात्वावच्छिन्न किं गङ्गात्वावच्छिन्न तीरनिष्ठ अधिकरणत्वबोधकः एव सप्तमी विभक्तिप्रत्ययः। एकत्र तावत् आरोपितः अस्ति। यदि शक्यतावच्छेदकम् आरोपितं स्यात्, आरोपितशक्यतावच्छेदकावच्छिन्न पदार्थः यदा गृह्यते तदानीं तत्र व्यापारः लक्षणा इत्युच्यते। तदपि शक्तिः एव तत्रैव लक्षणा इति शक्तिभेदः एव लक्षणा इति। आवश्यकता एव नास्ति किल? तन्मास्तु। इदानीं सप्तमी विषये सप्तम्याः सामीप्यमर्थः इति उक्तं किल, तस्य आवश्यकता का? किं कुत्र पद्मनाभदत्तः इति कः सः? किम् उक्तं? भवतु एतत् सर्वं विचिन्त्य वदतु। अत्र तावत् सर्वे सर्वार्थवाचकाः सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति लक्षणा सम्पूर्णतया निराकृता वर्तते। तदानीं पृथक् शक्तित्वेन नाङ्गीकारः तावदेव। इदानीमेव उक्तं किल, पृथक् लक्षणा इति पृथक् काचन शक्तिः इति नाङ्गीकारः। तत्र शक्त्या एव बुध्यते खलु। तर्हि लक्षणा तदेव लक्षणा इति अन्यैः व्यवहृते इति वक्तव्यम्। अन्यैः तावत् लक्षणा इति पृथक् कश्चन व्यापारः अङ्गीक्रियते। पृथक् व्यापारः इति पृथक् परिगणनं मास्तु। तत्र शक्तिव्यापारे एव तस्य अन्तर्भावः, शक्तिविशेषः एव। शक्यतावच्छेदकं वास्तविकशक्यतावच्छेदकावच्छिन्न पदार्थपरः यदि शब्दः तर्हि सः शक्तिः। आरोपितशक्यतावच्छेदकावच्छिन्न पदार्थनिरूपकः यदि शब्दः, पदार्थबोधकः यदि शब्दः, तर्हि तत्र विद्यमानः व्यापारः लक्षणा। परन्तु नागेशैः आरोपित एवमपि न वदति। इत्युक्ते
स्त्रीतात्पर्ये सर्वे सर्वार्थवाचकाः, परन्तु स्वकपोलकल्पितं न भवेत्, परन्तु परम्परायां यत् आगच्छति चेत् इत्युक्ते सामान्यबोधविषयकः शक्ति एवं विशेषबोध साक्षात् शब्दः न स्पन्द्यते, सामान्य दृष्ट्वा वदतु एकवारं, पुनः तत्र दृष्ट्वा वदतु। इदानीं किं सर्वम् एतत् सर्वं निर्दिष्टविषयं किञ्चित् उपादेय सम्पूर्णतया पाठितं किल? एकत्रैव किञ्चित् किमस्ति? अच्छा, एवमपि वृक्षः तदेव एतेन पञ्चमीजन्य अपादानत्वबोधे सकर्मकधातुजन्योपस्थितिर्हेतुत्वमिति समाधानाभासोऽप्यपास्तः तत् त्यक्तं वा? भवतु। अनन्तरं सर्वं पाठितं वा? सर्वं पाटलिपुत्रात् इति सर्वं तावत्पर्यन्तं पाठितं भवतु। इदानीम् उद्देश्यश्चतुर्थ्यर्थः, चतुर्थ्याः अर्थः उद्देश्यः, तथा हि संप्रदाने चतुर्थी संप्रदाने चतुर्थी। किमर्थं संप्रदाने चतुर्थी इति सः निर्दिशति? चतुर्थी संप्रदाने इति किल निर्देष्टव्यं? सूत्र आनुपूर्वी कथमस्ति? तथा च इति यदि वक्तव्यं तर्हि चतुर्थी संप्रदाने इति एव किल वक्तव्यं? संप्रदाने चतुर्थी, अतः अनुकरणरूपः स्यात् किल? भवतु। तच्च कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रात् ज्ञायते। तच्च संप्रदानं किं रूपं? कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रात् ज्ञायते। कः अर्थः? कर्मणा करणभूतेन यमभिप्रैति ईप्सति तत्कारकं संप्रदानम् इत्यर्थकात् उद्देश्यम्। कर्मणा यम अभिप्रयति, उदाहरणं स्वीकुर्मः। देवदत्तः विप्राय गां ददाति, दानं व्यापारः, देवदत्तः कर्ता। कर्मणा तत्र कर्मकारकम् अस्ति गौः, दानक्रियायां देवदत्तः कर्ता अस्ति, गौः कर्मकारकं, गौः एव कर्मकारकं। स्वस्वत्वनिवृत्तिपूर्वकं परस्वत्वापादनं दानं। गौः विद्यते, गवि स्वस्वत्वं विद्यते। स्वस्वत्वम् इत्युक्ते देवदत्तस्वत्वं विद्यते, देवदत्तनिरूपितस्वत्वं विद्यते गवि। तन्निवृत्तिः इतः परं भविष्यति। तदनन्तरं परस्वत्वं तत्र आपाद्यते। परः इति विप्रः प्रकृते उद्दिष्टः। इतः परं दान अनन्तरं तावत् विप्रस्वं भवति, सा गौः। एवञ्च गवि स्वस्वत्वनिवृत्तिः प्रथमं भवति, निवृत्तिपूर्वकं परस्वत्वापादनं भवति। एतदेव फलं। कस्य फलं? दानम् इति, दानव्यापारस्य एतदेव फलं। यथा वा अधिश्रयणादि अधश्रयणान्तव्यापारजन्यं फलं विक्लित्तिरूपम् अस्ति, तद्वत् दानव्यापारजन्यं फलं किं रूपं भवति इत्युक्ते स्वस्वत्वनिवृत्तिपूर्वकपरस्वत्वापादनं तद्रूपं भवति। तच्च फलं कुत्र भवति? गवि एव भवति। एवञ्च गौः एव कर्मकारकं। कर्मणा यम् अभिप्रय ब्राह्मणः विप्रः ददाति, एवञ्च विप्रे दानक्रिया अस्ति, विप्रे अभिप्रायक्रिया अपि अस्ति। प्रथमं दानात् पूर्वं काचन अभिप्रायः नाम इच्छा इति स्वीक्रियताम्। ईप्सति, इच्छति। यतः दानात् पूर्वं यदि इच्छा स्यात् तदानीमेव दानं भवति।
एवं च गवा दानक्रियायां कर्म अस्ति गौः, तदनन्तरम् इच्छा इति अन्यापि क्रिया कुत्र अस्ति? ब्राह्मणे अस्ति। यदि इच्छा स्यात् तर्हि तत्र करणं किञ्चित् स्यात् किल? करणम् अस्ति कर्मकारकं। दानक्रियायां यत् कर्मकारकं गौः, सा गौः अभिप्रायक्रियायां करणमस्ति, अत एव कर्मणा इति करणे तृतीया प्रयुक्ता। कर्म तावत् दानक्रियायां कर्म अस्ति, परन्तु अभिप्रायक्रियायां किमस्ति? करणमस्ति। एवञ्च दानक्रियायां कर्मीभूतेन पदार्थेन, दानक्रियायां कर्मीभूतं पदार्थं करणत्वेन आदाय या इच्छाक्रिया विद्यते तस्याम् इच्छायां यत् कर्मकारकम् अस्ति तत् दानक्रियायां सम्प्रदानं भवति। कर्मणा அப்பதான் புரியும். சுத்தி வளைச்சல் நான் பங்கி புரியறதுக்காக நான் சொல்றேன், இந்த பங்கி புரியணுமேன்றதுக்காக நான் சொல்றேன், சுத்தி வளைக்கல. ஆமாம், இப்போ இந்த பங்கி புரியணும்ல, நான் இப்படி சொன்னா தானே புரியும். கர்மணா, கர்மனான எந்த கர்மாவை வாங்கிக்கணும்? தானக்கிரியில கர்மா. கர்மணா எம் அபிப்ரயிதி, யாரை அபிப்பிராயப்படுறாரோ. இப்போ எம்னு எப்படி சொன்னார்? எம்னு வந்து த்விதியா விபக்தியாச்சே, கர்மகாரகமாச்சே. அபிப்ரயிதி என்பது அபிப்பிராய கிரியையில் எம்முன்று எச்சப்தவாச்சியா அபிப்பிராயக்ரியாயாம் கர்மகாரகம் அஸ்தி. எத்யபி விப்ரஹா, இதெல்லாம் இன்றைக்கு ஒரு வயசு வந்தால் தான் நம்ம சொல்ல முடியும். சின்ன பசங்க சொன்னால் புரியுறதா நான் கேட்குறேன், வாஸ்தவமாக தான் சொல்கிறேன். நான் அப்போ தான் வந்து சேர்ந்துருக்கான், அவன் 14 வயசு, நான் 15 வயசு ஆகிறது. சித்தங்களை அர்த்தங்களை பிரித்து புரிஞ்சு அந்த வயசில் வந்து இதை சொன்னால் அவன் எப்படி இது விஸ்லேஷம் பண்ணி எப்படி புரிஞ்சுப்பான்னு எனக்கு புரியல. இது வேற அது வேறன்னு அவனுக்கு ஒரு கிளாரிட்டி வயசாகணுமேன்னு தோன்றது. கர்மனா கரணம் இல்லட்டா என்ன ஆகிடும், டென்ஷன் ஆகி அவன் வேற எந்த நினச்சிடுவான். நான் ஒன்று சொல்லிட்டு இருப்பான், அவன் ஒன்று நினச்சிட்டு இருப்பான். நான் சுலபமாக சொல்லிட்டு இருப்பான், அவன் டைட்டாக நினச்சிட்டு இருப்பான். நான் டைட்டாக சொல்லிட்டு இருப்பான், அவன் சுலபமாக நினச்சிட்டு இருப்பான். இது எல்லாமே எல்லா ஸ்டூடெண்ட்ஸுக்கும் இருக்கக்கூடிய சிரமம். அந்த வித்தியார்த்தி தசையில் வர்றது கஷ்டம்தான். அது எல்லாருமே எடுத்தோன்னே புரிஞ்சுட்டு இருப்பான்னா சொல்லணும். நாங்களாம் கூட என்ன அப்புறம் நாளாக தான். அப்போ ஆத்தியார் நடத்தும் போதே இதே ஸ்டைல் அப்படி. அதனால தான் ஆச்சாரியா பாதமாதத்தே தானே சொல்கிறோம், பாதம் சிஷ்ய ஸ்வமேதையா சொல்கிறோம். கர்மனா கரணபூத்தேன சந்தேகம் வரும். பங்கிய கர்மனா கரணபூத்தேனன்னு இருக்கு. என்னடா கர்மகாரகத்தை போய் ஒரு கரணம்ன்றாலே, கரணபூத்தேன கர்மனானா यदि कर्मस्य तदानीं करणं न भवितुम् अर्हति, यदि करणं तदानीं कर्म न भवितुम् अर्हति. कर्मणा करणभूतेन என்றார். என்ன அது, என்ன நினச்சிருக்கார் அவர்? அப்போ நான் பிரித்து சொல்லணும். நான் எம் அபிப்ரயிதி ஈப்சதி தத் காரகம் சம்பிரதானம் இத்தியர்த்தகம் தத் சூத்திரம். ஏவஞ்ச உத்தேஷ்யம், உத்தேசம்னு சொன்னாலே ஒரு இச்சையில் இச்சா விஷயா யா அஸ்தி. ஏவஞ்ச தானம் இது அந்யத், இச்சா இது அந்யா. தானாத் பூர்வம் இச்சா அஸ்தின்னு ஒன்றத்தை கல்பிச்சுட்டு சொல்லிட்டு அதுக்கப்புறம் சொன்னால் சரியா, நீ யாருக்கு ஆசைப்படுறையோ அவன் தானக்கிரியில் சம்பிரதான காரகமாவான்னு சாதாரணமான அர்த்தம். கர்மனா யம் அபிப்ரயிதி இதமேவ சேஷித்வம். இதுக்கு என்ன பேர்? இதமேவ சேஷித்வம். உத்தேஷ்யத்வம். உத்தேஷ்யம் சேஷி, உத்தேஷ்யம் சேஷி. எல்லாம் நீங்கள் சேஷின்னு பகவானை தானே சொல்கிறீங்க இல்லையா? எல்லா தானக்கிரியிலையும் யார் உத்தேசியமாக இருக்கார்? பகவான் தான் இருக்கார். ஆனால் அவருக்கு என்ன பேர்? சேஷின்னு பேர். இதமேவ சேஷித்வம். முதல்ல இச்சாக விஷயமாயிடுறார், அப்புறம் எந்த கர்மாவாக இருந்தாலும் அது அவருக்கு வந்துடுச்சு. சாப்பிட்டாலும் சரி, எனது எஜ்ஜுகோஷி எதஷ்னாசின்னு வருதா இல்லையா? மதர்ப்பணம்னு போது அவர் என்னவாயிடுவார்? சம்பிரதானமாக தானே ஆயிடுவார் அவர். இதமேவ சேஷித்வம் ததுத்தேஷ்யக இச்சா விஷயத்வம் ச சேஷத்வம் இத்யேவ பூர்வதந்திரே நிரூபிதம். அதயேவ பிராசனவன் மைத்ராபுருணாய தண்ட பிரதானம் இத்தியதிகரணே
क्रीते सोमे मैत्रावरुणाय दण्डं प्रयच्छति इति विहितं दण्डदानं न प्रतिपत्तिः किन्तु चतुर्थी श्रुत्यर्थ कर्मेति तत्र निर्णीतं पदकाय वस्त्रं ददाति इत्यपि खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति भाष्योदाहरणात् इष्टमेव. नाளைக்கு பார்க்கலாமா? श्रीलक्ष्मी रमणं नवमी गौरी रमणरूपं स्फोटरूपं यतः सर्वं जगदे तद्विवर्तते. ஃபைலுக்கு நேம் போடணுமா நீங்கள்? எனக்கு இது மாதிரி வரமாட்டேன்றத ஏன் சார்? வேறு மாதிரி வருது.